श्रीगुरुभ्यो नमः। सर्वेभ्यः सुप्रभातम्। अधुना आरभामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोष्टं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय सा विद्याया विमुक्तये आयासाय परं कर्म विद्यान्यशिल्पनैपुणम्। अनुवर्तय। श्री गुरुभ्यो नमः। प्रणामाः सर्वेभ्यः। ह्यस्तनम् अवगतं खलु? आमाचार्य नमस्कारः, सुप्रभातम्। तर्हि ह्यः अस्माभिः किं चिन्तनं कृतम् इति चेत् तत्र तृतीयं प्रयोजनं यदुक्तम् आसीत् लकारोपदेशस्य नृत्याद्यर्थं लकारोपदेशः कर्तव्यः इति यत् तृतीयं प्रयोजनम् उक्तम् आसीत् पूर्वं तद् निराकर्तुं वार्तिकमारब्धम् एकदेशविकृतस्य अनन्यत्वात् प्रत्यादयः इति। तत्र लकारस्य ऋकारे रेफद्वये द्वयं वर्तते। तत्र एकदेशस्य रेफस्य स्थाने लत्वे कृते एकदेशविकृते सत्यपि तद् अन्यवद् न भवति इति कृत्वा सः ऋकारः ऋकारत्वेनैव परिगण्यते। तर्हि ऋकारावस्थायामेव कार्याणि भवन्ति इति कृत्वा लकारोपदेशः न अपेक्षितः इति चिन्तनं कृतं ह्यः। तदुपरि पुनः आक्षेपोऽपि कृतः यदि एकदेशविकृतन्यायः सर्वत्रापि आश्रियते तर्हि राजकीयम् इति रूपं न सिद्ध्यति इति। यतः तत्र राजकीयम् इत्यत्र राजन् शब्दात् छ प्रत्यये कृते छ प्रत्यये पुनश्च राजन् इत्यत्र ककारे अन्तादेशे चकारस्य स्थाने ईय इत्यादेशे राजकीयम् इति रूपं सिद्धं। तत्र राजन् इत्यत्र यद्यपि अन्त्यस्य नकारस्य स्थाने ककारादेशः जातः तथापि राजन् इति शब्दः अन्यवत् न परिगण्यते। यद्यपि एकदेशः विकृतः चेदपि राजन् इत्यनेनैव तस्य ग्रहणं भवति इति कृत्वा अल्लोपो नः इत्यनेन सूत्रेण अनः अकारस्य लोपः स्यात् इति आक्षेपः कृतः। एतावत् चिन्तनं कृतं ह्यः। अग्रे गन्तुं शक्यते खलु? आमाचार्य पठन्ति वा पङ्क्तिम्? प्रत्याख्यान समाधान भाष्यम् एकदेशविकृतमनन्यवत् षष्ठी निर्दिष्टस्येति राज्ञः कच इत्यत्र राजन् शब्दः षष्ठी निर्दिष्टः न तु अन् इति लोपाभावः। इदानीं राजन् इत्यत्र दोषः भवति इति कृत्वा किं कर्तव्यम्? एकदेशविकृतन्यायः न सर्वत्रापि आश्रयणीयः इति आक्षेपे कृते समाधानं दीयते। एकदेशविकृतन्यायः यः वर्तते सः न सार्वत्रिकः। तर्हि कुत्र प्रवर्तते इति चेत् षष्ठ्या यत्र निर्देशः वर्तते तत्र केवलम् एकदेशविकृतन्यायः प्रवर्तते इत्यर्थः। तर्हि राजकीयम् इत्यत्र पश्यन्तु, राज्ञः कच इति सूत्रमस्ति। राज्ञः कच इत्यनेन सूत्रेण राजन् इत्यत्र नकारस्य स्थाने ककारादेशः क्रियमाणः। तर्हि राज्ञः इति राजन् इति सम्पूर्णः शब्दः षष्ठ्या निर्दिष्टः। सम्यक् वा? राज्ञः इत्यत्र राजन् इति यः शब्दः सः शब्दः सम्पूर्णः षष्ठ्या निर्दिष्टः वर्तते, न तु तदेकदेशः अन् इति। सम्यक् वा? तर्हि अन् इति विषये एकदेशविकृतन्यायः न प्रवर्तते। किमर्थम् इति चेत् तस्य षष्ठ्या निर्दिष्टत्वाभावात्। अन् इति एकदेशः षष्ठ्या न निर्दिष्टः, अपि तु राजन् इति सम्पूर्णः शब्दः षष्ठ्या निर्दिष्टः, परन्तु सम्पूर्णस्य शब्दस्य अस्माभिः कार्यं न क्रियते। केवलम् अनः अकारस्य तत्र लोपविषये खलु चिन्तनं कर्तव्यं वर्तते इदानीं। तर्हि अन् इत्यत्र नकारस्य कारादेशः जातः एकदेशस्य। सम्यक् वा? तर्हि अत्र इदानीं राज्ञः कच इत्यत्र षष्ठ्या निर्दिष्टत्वं नास्ति इति कृत्वा एकदेशविकृतन्यायः अत्र न प्रवर्तते। यदि एकदेशविकृतन्यायः अत्र न प्रवर्तते तर्हि राजन् इत्यत्र ककारादेशे जाते
अन् इति तत्र इदानीं न प्राप्यते इति कृत्वा किं न भवति अल्लोपो नः इत्यनेन सूत्रेण अकारस्य लोपापत्तिरपि नास्ति। तेन च राजकीयम् इति इष्टमेव रूपं सिद्ध्यति। तदेव उच्यते एकदेशविकृतम् अनन्यवत् षष्ठी निर्दिष्टस्य। प्रतिपकारः वदति राज्ञः कच इत्यत्र राजन् शब्दः षष्ठी निर्दिष्टः न तु अन् इति। अन् इति एकदेशः न षष्ठ्या निर्दिष्टः, राजन् इति सम्पूर्णः शब्दः एव षष्ठ्या निर्दिष्टः वर्तते इति कृत्वा अत्र एकदेशविकृतन्यायः न प्रवर्तते। स्पष्टम्? स्पष्टम्। आम् आचार्य, स्पष्टम्। तर्हि इदानीम् अत्र नकारस्य लोपापत्तिरपि नास्ति। तेन च राजकीयम् इति इष्टं रूपं सिद्धम्। तर्हि एकदेशविकृतन्यायः षष्ठ्या निर्दिष्टत्वं यत्र वर्तते, षष्ठी यत्र विभक्तिः निर्दिश्यते तत्र केवलं प्रवर्तते इति उक्तम् इदानीम्। यदि एवम् उच्यते, षष्ठी निर्दिष्टस्य केवलम् एकदेशविकृतन्यायः प्रवर्तते इति यदि उच्यते तर्हि क्वचित् दोषः भवति। कुत्र इति अग्रे उच्यते। पठन्ति वा? प्रयोजनवादिभाष्यं यदि षष्ठीनिर्दिष्टस्य इत्युच्यते क्लुप्तशिख इति प्लुतो न प्राप्नोति न ह्यत्र ऋकारः षष्ठीनिर्दिष्टः कस्तर्हि रेफः। पश्यन्तु, क्लृप्तशिखः इत्यत्र प्लुतः विहितः वर्तते। केन इति चेत् गुरोर्नृतो इत्यनेन सूत्रेण। सत्यं खलु? लकारस्य प्लुतः तत्र विहितः केन इति चेत् गुरोरनृतो इत्यनेन सूत्रेण। इदानीं किम् उच्यमानमस्ति अत्र इति चेत् क्लृप्तशिखः इत्यत्र किं न प्राप्नोति, प्लुतस्वरः न सिद्ध्यति अत्र इति उच्यते। किमर्थं प्लुतस्वरः तत्र न सिद्ध्यति इति चेत् कृपोरोलः इत्यनेन सूत्रेण तत्र ऋकारस्य यः अवयवः रेफः तस्य स्थाने लत्वे कृते लकारः सिद्धः क्लु इत्यत्र। सम्यक् वा? कृ इति आसीत् ऋकारः, तत्र ऋकार एकदेशः यः रेफः अथवा तु ऋकारावयवः यः रेफः तस्य स्थाने यदा कृपोरोलः इत्यनेन सूत्रेण लत्वं क्रियते तदा लकारः सिद्ध्यति, क्लु इति भवति तदा। सम्यक् वा? अत्र पश्यन्तु, इदानीं कृपोरोलः इत्यत्र सूत्रे रः इति रेफः षष्ठ्या निर्दिष्टः वर्तते, न तु ऋकारः। सत्यं? तर्हि अत्र इदानीं किं नास्ति, षष्ठी निर्दिष्टत्वं नास्ति इति कृत्वा किं न स्यात्, प्लुतस्वरः अत्र न स्यात्। सम्यक्? अर्थात् किम्, एकदेशविकृतन्यायः अत्र न प्रवर्तते। षष्ठी रेफः षष्ठी निर्दिष्टः वर्तते, न तु ऋकारः इति कृत्वा ऋकारस्तु इदानीम् अन्यवद् भवति इत्यर्थः स्वीकर्तव्यः। सम्यक् वा? अन्यवद् भवति इत्युक्ते सः लकारत्वेन परिगृह्यते। तर्हि अत्र इदानीं प्लुतः न स्यात् इति प्रयोजनवादिनः आक्षेपः। अवगतं वा? श्रूयते खलु? आचार्य, आम् आम् श्रूयते आचार्य, किन्तु रेफ तथा च ऋकारस्य तु किं वदामः सावर्ण्यम् इति तत्र अंशः अस्ति खलु आचार्य? किं किं नावगतम्? इत्युक्ते ऋकार तथा च रेफ मध्ये सावर्ण्यम् अस्ति खलु, तत्र एक अंशः ऋकारे रेफस्य अंशः अस्ति। सत्यं, ऋकारे हा रेफस्य अंशः वर्तते। हा हा तर्हि आम् इदानीं तदंशः यः रेफः सः हा कृपोरोलः इत्यत्र सूत्रे निर्दिष्टः, न तु ऋकारः एव। आम् आम् सम्यक् वा? तर्हि तर्हि आम् आम् तर्हि ऋकारः तु अवश्यम् अन्यवद् भवत्येव। यतः ऋकारविषये विकृतन्यायः न प्रवर्तते इदानीं। किमर्थम् इति चेत् ऋकारः षष्ठ्या न निर्दिष्टः खलु। षष्ठी निर्दिष्टत्वं यत्र अस्ति तत्र केवलम् एकदेशविकृतन्यायः प्रवर्तते। तर्हि ऋकारस्तु अत्र न षष्ठ्या निर्दिष्टः खलु इदानीम्। आम् आचार्य, सत्यं खलु? आम् तर्हि अवगतम्। षष्ठी निर्दिष्टत्वं तत्र नास्ति इति कृत्वा
एकदेशविकृतन्यायः तत्र न प्रवर्तते, तथा सति ऋकारः अन्यवद् भवति, लृकारवद् भवति। तर्हि गुरोरनृतो इत्यनेन सूत्रेण अत्र प्लुतः न सिद्ध्येत इति दोषः। अवगतम्? आमाचार्य स्पष्टमस्ति। यदि षष्ठी निर्दिष्टस्य इत्युच्यते क्लुप्तशिखः इति प्लुतो न प्राप्नोति, न हि अत्र ऋकारः षष्ठीः निर्दिष्टः, कस्तर्हि रेफः। प्रदीपं पठन्ति वा? न, तत्र किमपि नास्ति। प्रदीपे तदेव उक्तं, यद्येवं कृपोरोलः इत्यत्रापि ऋकारः षष्ठ्या न निर्दिष्टः इति अनन्यत्वं न प्राप्नोति इत्याह। अवगतम्? तदेव उक्तम्। यद्येवम् इत्युक्ते यदि षष्ठीनिर्दिष्टस्यैव किम एकदेशविकृतन्यायः प्रवर्तते इति उच्यते, तर्हि कृपोरोलः इत्यत्र ऋकारः षष्ठ्या न निर्दिष्टः, अपि तु रेफः षष्ठ्या निर्दिष्टः इति कृत्वा ऋकारस्य अन्यत्वं भवत्येव तत्र। स्पष्टम्? आमाचार्य इदानीम् एकः प्रश्नः न आगतः वा? अत्र कश्चन प्रश्नः भवति वा? एकः प्रश्नः भवेत्। अस्ति वा कोऽपि प्रश्नः? अहं वदामि वा? पश्यन्तु। ऋकारस्य विषये अस्ति वा प्रश्नः आचार्य? किं किम्? ऋकारस्य विषये प्रश्नः भवेत् वा अत्र न, संशयः? लृकारस्य विषये संशयः न भवेत्, ऋकारस्य विषये एव संशयः भवेत् अत्र। पश्यन्तु, इदानीं केन सूत्रेण अत्र प्लुतः क्रियमाणः? गुरोर् गुरोर्नृत तेन न तेनैव अवश्यं गुरोर्नृतो इत्यनेन सूत्रेण गुरोर् प्लुतः क्रियते। इत्यनेन आम् भवितुमर्हति वा अत्र? गुरोर्नृतः इत्यनेन। इदानीं सूत्रस्य अर्थं न स्मरामि आचार्य सम्यक्तया। ऋकारभिन्नः यः गुरुवर्णः, ऋकारभिन्नः यः गुरुवर्णः तस्य प्लुतः विधीयते इति सामान्यः अर्थः। अस्तु अस्तु, अहम् अग्रिमं वदामि, तदनन्तरं प्रश्नः भवेत्। अग्रिमम् एकं निरूपणं करोमि चेत् तदा प्रश्नः भवेत्। पश्यन्तु, इदानीम् अग्रे किमुच्यते इत्युक्ते, तैः किमुक्तं, ऋकारः षष्ठ्या न, षष्ठीनिर्दिष्टत्वं ऋकारस्य अत्र नास्ति, सत्यं खलु? अतः ऋकारः अन्यवद् भवति, अर्थात् लृकारवद् भवति इति साधितम्। सत्यम्? आमाचार्य अग्रे इदानीं किम् उच्यते इति चेत्, ऋकारः अपि अत्र षष्ठ्या निर्दिष्टः वर्तते इति उच्यते। तर्हि इदानीं पश्यन्तु, ऋकारः ऋकारः षष्ठ्या न निर्दिष्टः इति कृत्वा अन्यवद् भवति इत्युक्ते लृकारवद् भवति, अतः तत्र लृकारस्य प्लुतः स्वरः विधीयते। सम्यक् वा? गुरोरनृतो इत्यनेन सूत्रेण तदा क्लृप्तशिखः इति सिद्ध्यति। इदानीं किम् उच्यते अग्रे इति चेत्, नास्ति, अत्र ऋकारः यः वर्तते सः अपि षष्ठी निर्दिष्टः एव। कुत्र इति चेत् कृपोरोलः इति सूत्रे। तर्हि न दृश्यते खलु तत्र इति चेत् तत्र कथम् अविभक्तिकः निर्देशः वर्तते इति उच्यते। पङ्क्तिं पठन्ति वा? हरि ओम्, श्रूयते खलु मम ध्वनिः? आमां श्रूयते। प्रत्याख्यान प्रत्याख्यात्र भाष्यम्। ऋकारोऽप्यत्र षष्ठी निर्दिष्टः, कथम् अविभक्तिकः निर्देशः, कृपः उः रः लः कृपोरोलः इति। अवगतं वा? उः इति आम्। ऋकारस्य षष्ठी विभक्तिः। आमाचार्य सम्यक् वा? ऋकारस्य आम् इति किं ऋकारस्य ऋकारस्य षष्ठी विभक्तिः, परन्तु अत्र आम्। अविभक्तिकः निर्देशः वर्तते इति कृत्वा किं न जायमानमस्ति? ऋकारः न श्रूयमाणः। सम्यक्? तर्हि कृपोरोलः इत्येव श्रूयते अत्र, परन्तु विभागः कथं वर्तते? कृपा उहुरः लः कृपोरोलः इति तत्र विभागः कर्तव्यः। तर्हि अत्र इदानीम् उः इति ऋकारः अपि षष्ठ्या निर्दिष्टः खलु? आमाचार्य तर्हि षष्ठीनिर्दिष्टत्वम् अस्ति इति कृत्वा एकदेशविकृतन्यायः अत्रापि प्रवर्तते। यदि प्रवर्तते तर्हि
ऋकारस्य यः एकदेशः रेफः तस्य यद्यपि लत्वं क्रियते तथापि सः ऋकारः अन्यवद् न भवति, ऋकारत्वेनैव परिगण्यते। सत्यम्? एवं आम् खलु? आचार्य, स्पष्टम्। आम्, अत्र एव प्रश्नः अस्ति आचार्य, कः अवगतम् प्रश्नः? इदानीम्। कः प्रश्नः भवति इदानीम् अत्र? अत्र ऋकारस्य एव, यतो सूत्रे तु न दृश्यते, किन्तु सत्यम्, इतोपि एकः प्रश्नः भवति, इतोपि एकः प्रश्नः भवति अत्र। तर्हि पश्यन्तु, इदानीं ऋकारः अन्यवद् न भवति, ऋकारत्वेनैव परिगण्यते। तर्हि इदानीं तत्र ऋकारस्य प्लुतः स्वरः भवति, केन? गुरोरनृतो इत्यनेन सूत्रेण। सत्यम्? अत्र इदानीम् एकः प्रश्नः भवेत्। गुरोरनृतो इत्यनेन सूत्रेण तु ऋकारभिन्नस्य प्लुतः विधीयते। कस्य? अनृतः इति तत्र ऋकार भिन्नस्य, ऋकारस्य तु न भवति, ऋकार भिन्नस्य पृथः भवति इति उच्यते। अत्र तु इदानीं ऋकारस्य एव पृथः क्रियते, इदं कथम्? अवगतः वा प्रश्नः? आम् आचार्य, अवगतम्। हम्म? स्पष्टमेतावत्? अग्रे अस्ति अयमेव विचारः, अग्रे भाष्यकारैः एव स्वयं कृतः वर्तते, परन्तु अस्याम् अवस्थायाम् अयं प्रश्नः तु आयाति। यतः प्लुतः तावत् ऋकारस्य एव क्रियते, तर्हि तत्र सूत्रे तावत् अनृतः इति ऋकारस्य किं कृतं वर्तते? प्रतिषेधः कृतः। तर्हि इदानीं कथम् अत्र ऋकारस्य कृतः स्यादिति संशयः भवति, परन्तु अस्य विषये अग्रे पुनः चर्चा कृता वर्तते, तदा स्पष्टं भविष्यति तत्। एतावत्पर्यन्तं स्पष्टं वा? अत्र इदानीं तर्हि ऋकारः अपि षष्ठ्यां निर्दिष्टः इति साधितं तैः। सम्यक्? अतः अग्रे पुनः उच्यते, पठन्ति वा पङ्क्तिम्? प्रत्याख्यातुरेव भाष्यम् अथवा पुनरस्तु अविशेषेण अथवा इति अविशेषेण पठन्तु पठन्तु। अथवा इति षष्ठीनिर्दिष्टस्य इति नापेक्ष्यते। अविशेषेणैव एकदेशविकृतन्यायः प्रवर्तते इति वदामः। अविशेषेण इत्युक्ते विशेषेण षष्ठीनिर्दिष्टत्वं यत्र तत्र केवलं प्रवर्तते इति नास्ति, सर्वत्रापि प्रवर्तते इति वदामः। सम्यक् वा? प्रथमं यदुक्तं तत् षष्ठीनिर्दिष्टस्य केवलम् एकदेशविकृतन्यायः प्रवर्तते इति मास्तु, अविशेषेण सर्वत्रापि एकदेशविकृतन्यायः प्रवर्तते इति वदामः इति चेत् पूर्वं तर्हि दोषः दर्शितः खलु? कुत्र दोषः भवति? अविशेषेण यदि एकदेशविकृतन्यायः प्रवर्तते इति उच्यते तर्हि कुत्र दोषः स्यात्? किं रूपं न सिद्ध्यति? रेफस्य विषये भवति वा अत्र आचार्य? किं रूपं न सिद्ध्यति इति दोषः उक्तः? अत्र स्पष्टतया प्रश्नं न अवगतम् आचार्य, एकवारं वदति वा? प्रश्नः मम कः इत्युक्ते, यदि एकदेशविकृतन्यायः सर्वत्रापि प्रवर्तते तर्हि क्वचित् दोषः भवति इति पूर्वं दर्शितं खलु? राज्ञः कच इत्यत्र राज्ञः कच राजकीयम् इत्यत्र अल्लोपो नः इति अनः अकारस्य लोपः प्राप्नोति यदि एकदेशविकृतन्यायः सर्वत्रापि प्रवर्तते तर्हि इति उक्तं पूर्वं। सम्यक् वा? तत्र दोषः भवति इति कृत्वा एव किमुक्तमासीत्? यत्र षष्ठीनिर्दिष्टत्वं तत्र केवलं प्रवर्तते इति तत्र समाधानं दत्तम्। इदानीं पुनः किमुच्यमानम्? अविशेषेणैव एकदेशविकृतन्यायः प्रवर्तते इति वदामः चेदपि दोषः नास्ति इति वदन्तः सन्ति पुनः। अर्थात् षष्ठीनिर्दिष्टत्वं यत्र तत्र केवलम् अयं न्यायः प्रवर्तते इति न, सर्वत्रापि प्रवर्तते इति वदन्ति चेत् पूर्वं दोषः दर्शितः खलु इति पुनः आक्षेपः स्मार्यते। न च उक्तं राज्ञः कच राजकीयम् अल्लोपो नः इति प्राप्नोति इति पूर्वं दोषः उक्तः खलु इति आक्षेपः स्मार्यते। सम्यक्? आम् हम्म? अतः किं तदर्थं समाधानं दीयते अग्रे?
पङ्क्तिं पठन्ति वा? आक्षेपबाधकभाष्यम्। आक्षेप स्मारणभाष्यम् इति किल? हा, तद् मया पठितं। ननु चोक्तं राज्ञः कच राजकीयम् अल्लोपो नः इति प्राप्नोति इति। तद् आम् अतः आम् आक्षेपः स्मारितः। अग्रिमं पठन्तु। आम् आक्षेपबाधकभाष्यं नैष दोषः वक्ष्यत्येतत् स्वादीनां सम्प्रसारणे नकारान्तग्रहणम् अनकारान्तप्रतिषेधार्थम् इति तत् प्रकृतम् उत्तरत्रानुवर्तिष्यते अल्लोपो नः नकारान्तस्य इति। हा, पश्यन्तु इदानीं ते किं वदन्ति इति चेत् यद्यपि अविशेषेण एकदेशविकृतन्यायः प्रवर्तते तथापि दोषः नास्ति इति अल्लोपो नः इति यः दोषः दर्शितः तं दोषं वारयन्ति। कथम् इति चेत् अष्टाध्यायीम् एकं सूत्रं पठितं वर्तते। श्वयुवमघो नाम तद्धिते इति एकं सूत्रमस्ति। अतद्धिते तद्धितभिन्नप्रत्यये परे श्वयुव अनन्तरं मघ इत्येतेषां सम्प्रसारणविधानं क्रियते अनेन सूत्रेण। सत्यं वा? तत् सूत्र अनन्तरम् अग्रे अल्लोपो नः इति सूत्रं पठितं वर्तते। किं? श्वयुव मघो नाम तद्धिते इति यत् सूत्रं वर्तते सम्प्रसारणविधायकं सूत्रं, तत् सूत्रानन्तरम् अल्लोपो नः इति सूत्रं वर्तते। तत्र श्वयुव इति यत् सूत्रं, तत् सूत्रे श्वादीनां सम्प्रसारणे किं वार्तिकमेकं वर्तते पश्यन्तु। श्वादीनां सम्प्रसारणे नकारान्तग्रहणम् अनकारान्तप्रतिषेधार्थम् इति एकं वार्तिकं पठितम्। अस्मिन् सूत्रे श्वयुवमघो नाम तद्धिते इति सूत्रे किं वार्तिकं पठितं? श्वादीनां सम्प्रसारणे नकारान्तग्रहणम् अनकारान्तप्रतिषेधार्थम् इति वार्तिकं पठितम्। कः अर्थः तस्य वार्तिकस्य इति चेत् नकारान्तग्रहणम् अनकारान्तप्रतिषेधार्थम्। अनकारान्तप्रतिषेधार्थम् इत्युक्ते नकारान्तग्रहणं कृतं वर्तते अत्र। किमर्थम् इति चेत् अनकारान्तस्य न भवति सम्प्रसारणम् इति ज्ञापयितुम्। नकारान्तस्यैव सम्प्रसारणं भवति, अनकारान्तस्य सम्प्रसारणं न भवति इति अनेन वार्तिकेन उच्यमानम्। श्व युव इति नकारान्तशब्दाः गृहीताः वर्तन्ते अत्र। पश्यन्तु सम्यक् वा? किमर्थं तत्र स्वादीनां सम्प्रसारणे कर्तव्ये नकारान्तग्रहणं किमर्थं कृतम् इति चेत् अनकारान्तस्य प्रतिषेधार्थम्। अनकारान्तशब्दानां सम्प्रसारणं न भवति इति प्रतिषेधार्थं नकारान्तग्रहणं कृतम् इति इदं वार्तिकं श्वयुव इति सूत्रे पठितं वर्तते। स्पष्टमेतावत्? आम् स्पष्टम्। इदं यद् वार्तिकं वर्तते श्वादीनां सम्प्रसारणे नकारान्तग्रहणम् अनकारान्तप्रतिषेधार्थमिति तद् वार्तिकम् अग्रिमसूत्रेऽपि अनुवर्तते। कुत्र अग्रिमं सूत्रं किमस्ति? अल्लोपो नः इति सूत्रम्। सम्यक्? तर्हि अल्लोपो नः इत्यत्रापि अनुवर्तनम् अस्य वर्तते। तर्हि कः अर्थः प्राप्यते इति चेत् अल्लोपो नः इत्यनेन सूत्रेण यः अनः अकारस्य लोपः क्रियमाणः सः नकारान्तस्यैव भवति, अनकारान्तस्य तु न भवति इति अर्थः प्राप्यते। एतावत् स्पष्टम्? स्पष्टम्। तर्हि राज्ञः कच इति सूत्रेण यदा राजन् इति शब्दे अन्त्यस्य नकारस्य स्थाने ककारादेशः क्रियते तदा राजन् इति शब्दः यद्यपि अन्यवद् न भवति तथापि तत्र किं राजन् इति नकारान्तत्वं तु न प्राप्यते। यद्यपि नकारस्य ककारादेशे कृते एकदेशे विकृते सति राजन् इति शब्दः अन्यवद् न भवति तथापि सः नान्तः तु न। तर्हि किमन्तः सः इदानीं? सः इदानीं किमन्तः? राजन् शब्दः अकारान्तः किमन्तः? अकारान्तः अकारान्तः वा न? कः आदेशः कृतः? ककारान्तः क आदेशः कृतः। तर्हि क आदेशः कृतः चेत् ककारान्तः जातः अस्ति। अकारान्तः आम्
सत्यं हम्म। तर्हि सः राजन् इति शब्दः इदानीं ककारान्तः न नकारान्तः तर्हि अल्लोपो नः इति सूत्रेण अत्र इदानीम् अनहाकारस्य लोपः भवितुमर्हति वा न भवति। अल्लोपो न नः इति भवति। सूत्रेण कस्य अकारस्य लोपः क्रियते न न हा नान्तस्य। अनन्तस्य अनन्तस्य नान्तस्य हा नान्तस्य नान्तस्य हा नकारान्तस्य शब्दस्यैव अल्लोपो नः इत्यनेन सूत्रेण अकारलोपः प्रवर्तते सत्यं परन्तु राजन् इत्यत्र तु किं नास्ति नकारान्तत्वं नास्ति ककारान्तत्वं वर्तते इति कृत्वा अल्लोपो नः इत्यनेन सूत्रेण लोपः तत्र न प्रवर्तते तस्मात् एकदेशविकृतम् अनन्यवत् इति यद् सर्वत्रापि प्रवर्तते चेदपि दोषः नास्ति राजकीयम् इति इष्टमेव रूपं सिद्ध्यति इति आशयः पश्यन्तु पङ्क्तिं पठामि नैष दोषः वक्ष्यत्येतत् श्वादीनां सम्प्रसारणे नकारान्तग्रहणम् अनकारान्तप्रतिषेधार्थम् इति तत् प्रकृतम् उत्तरत्र अनुवर्तिष्यते अल्लोपो नः नकारान्तस्य इति स्पष्टं स्पष्टम्। प्रदीपं पठन्ति वा नकारान्तस्येति न च राजन् शब्दः कादेशे कृते नकारान्तो भवति। श्वेव पुच्छे छिन्ने न पुच्छवान् इति भावः। यथा इदानीं पश्यन्तु श्वानः वर्तते श्वानः वर्तते तस्य पुच्छम् इदानीं नास्ति परन्तु यद्यपि तस्य पुच्छं छिन्नं तथापि सः श्वानः इत्येव अस्माभिः व्यवह्रियते सत्यं खलु शुनि पुच्छे नष्टे अस्माभिः किं सः श्वानः न इति उच्यते वा न न श्वानः उच्यते एव श्वानः एव सः सत्यं खलु तर्हि आम् यथा तत्र परन्तु तत् यद्यपि सः श्वानः इत्यनेन उच्यते परन्तु तस्य ग्रहणं पुच्छत्वेन गृह्यते वा सः न न यद्यपि श्वानः तथापि सः श्वानः पुच्छत्वेन न गृह्यते तथैव अत्रापि इदानीं राजन् शब्दः यद्यपि राजन् इत्यनेनैव गृह्यते तथापि किं नास्ति तत्र तस्य नान्तत्वेन तु ग्रहणं न भवति सम्यक् आम् तदेव आम् तत्र लिख्यते न च राजन् शब्दः कादेशे कृते नकारान्तः भवति कादेशे कृते सति राजन् शब्दः नकारान्तः न भवति यथा श्वेव पुच्छे छिन्ने न पुच्छवान् इति भावः पुच्छवान् अयं श्वानः इति व्यवहारः यथा भवितुं नार्हति तथा इत्याशयः आचार्ये अवगतम् आचार्य अत्र शङ्का अस्ति अत्र स्थानिवत् भावना भवति वा एवमेव शङ्का आगता कस्मिन् स्थानिवदादेशो अनल् विधौ स्थानिवद्भावः अल् विधौ स्थानिवद्भावः नास्ति सम्यक् अवगतम् ध्वनिः न श्रूयमाणा अस्ति मह्यं प्रायः तेषां समस्या अस्ति इति भाति समापयामः अद्याचर्ये तावत् हरि ओम् समापयामः सर्वेभ्यः प्रायः अवगतमिति भावयामः अधुना समापयामहे योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि
तत्कर्म यन्न बन्धाय सा विद्याया विमुक्तये आयासाय परं कर्म विद्यान्या शिल्पनैपुणम्।